एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रम् च आयुतं शिवपूजनम् कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनः सर्वाङ्गम् एकबिल्वं शिवार्पणम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रम् च आयुतं शिवपूजनम् कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपनः सर्वाङ्गम् एकबिल्वं शिवार्पणम् एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रम् च आयुतं शिवपूजनम् कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम् उमया सह देवेश